ओम श्री परमात्मने नमः अतत् सप्त दुर्गा शिव उवाच देवित्वं भक्तसुलभे सर्वकार्य विधायनी कलौही कार्यसिद्धर्तम उपायं ब्रूहि यत्नतः देवी उवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेन यम्बा स्य श्रीदुर्गासप्तश्लोकीस्तोत्रमन्त्रस्य नारायणऋषिः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवता श्रीदुर्गाप्रीत्यर्थे सप्तश्लोकी दुर्गापाठे विनियोगः ॐ ज्ञाना चेता देवी भगवती महामाया प्रयच्छति दुर्गे स्मृता हरसी भीतिमशेषज्तवस्त स्मृता मनिमतीवशुभा ददासी दारिद्र्यदुःखभयहारिणिकात्मदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्रम्बके गौरी नारायणी नमोऽस्तु ते परायने, सर्वस्यार्ति हरे देवी नारायणे नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्य प्राहिनो देवी दुर्गे देवी नमोस्तुते रोगानशेषानपहुष्टि दुष्का दुष्का तु कामन सकनानभिकान स्वामाश्रिताना न विपन्नराणाम स्वामाश्रिताया श्रेयता प्रयाति सर्वामाधा त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् इति सप्तश्लोकी दुर्गासम्पूर्णा दुर्गा माता की जय भगवती माता की जय अम्बिका माता की जय